ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 23 श्लोका 8। त्वत् भक्तमौलिः त्वद्भक्तमौलिः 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 अथ स अपि च अथ स अपि च त्वद्भक्तमौलिरथसोऽपि च त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं लक्षलक्षं त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि वर्षाणि हर्षुलमना हर्षुलमना भुवनेषु भुवनेषु कामं कामं वर्षाणि हर्षुलमना भुवनेषु कामं वर्षाणि हर्षुलमना भुवनेषु कामं त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं संगापयन् संगापयन् गुणगणं तव सुन्दरीभिः सुन्दरीभिः संगापयन् गुणगणं तव सुन्दरीभिः संगापयन् गुणगणं तव सुन्दरीभिः संग अतिरेकरहितः संग अतिरेकरहितः संगातिरेकरहितः संगातिरेकरहितः ललितं चचार ललितं चचार संगातिरेकरहितो ललितं चचार संगातिरेकरहितो ललितं चचार संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार